नमस्कारः। अष्टमवर्गस्य रुचिरा इति संस्कृतपाठ्यपुस्तकस्य अनुशिक्षणे भवतां हार्दं स्वागतम्। अद्य वयं 12 पाठस्य चतुर्थं भागं पठिष्यामः। पाठस्य नाम अस्ति कः रक्षति कः रक्षितः इति। अधुना पाठपरिचयं पश्यामः। प्रस्तुतः पाठः पर्यावरणरक्षणसन्दर्भे अस्ति। आधुनिककाले समाजे प्लास्टिक् इत्यस्य सर्वत्र उपयोगः दृश्यते। प्लास्टिक् इत्यस्य प्रयोगः पर्यावरणार्थं घातकः अस्ति। अतः प्लास्टिक् इत्यस्य दुष्परिणामान् ज्ञात्वा प्रदूषणस्य नियन्त्रणं कथं करणीयम् इति विषयः पाठे चर्चितः अस्ति। इदानीम् अग्रिमं संवादं पठामः। कचनार् वदति, भवतु बहुधा प्रयुक्तस्य प्लास्टिकस्य दूरगामिनः घातकान् परिणामान् वयं न द्रष्टुं शक्नुमः। प्लास्टिकं कदापि न गलति न च अपक्षीयते, यथा अन्यानि वस्तूनि विनश्य मृत्तिकायां विलीयन्ते। अधुना शब्दार्थान् पश्यन्तु। भवतु इत्यत्र भूधातुः लोट्लकारः प्रथमपुरुषः एकवचनम् अस्ति। अस्तु इत्यर्थः। बहुधा इति अव्ययपदम् अस्ति, इत्युक्ते बहुवारम्। प्रयुक्तस्य इत्यत्र प्र उपसर्गः युज् धातुः क्त प्रत्ययः। प्रयुक्त इति अकारान्तनपुंसकलिङ्गशब्दः षष्ठी विभक्तिः एकवचनम् अस्ति, अर्थात् कृतप्रयोगस्य। प्रयुक्तस्य प्लास्टिकस्य इत्यत्र प्रयुक्तस्य इति विशेषणम्, प्लास्टिकस्य इति विशेष्यम् अस्ति। दूरगामिनः इत्यत्र दूरगामिन् इति नकारान्तपुंलिङ्गशब्दः द्वितीया विभक्तिः बहुवचनम् अस्ति, अर्थात् दीर्घकालीनाः इति। घातकान् इत्यत्र घातक इति अकारान्तपुंलिङ्गशब्दः द्वितीया विभक्तिः बहुवचनम् अस्ति। विनाशकान् इत्यर्थः। परिणामान् इत्यत्र परिणाम इति अकारान्तपुंलिङ्गशब्दः द्वितीया विभक्तिः बहुवचनम् अस्ति, अर्थात् प्रतिफलम्। वयम् इत्यत्र अस्मद् इति दकारान्तसर्वनामशब्दः प्रथमा विभक्तिः बहुवचनम् अस्ति, अर्थात् छात्राः। द्रष्टुम् इत्यत्र दृश् धातुः तुमुन् प्रत्ययः अस्ति। एतत् अव्ययपदं दर्शनार्थम् इत्यर्थं बोधयति। शक्नुमः इत्यत्र शक् धातुः लट्लकारः उत्तमपुरुषः बहुवचनम् अस्ति, अर्थात् समर्थाः स्मः। कदापि इति अव्ययपदं कभीभि इति हिन्द्यर्थं बोधयति। गलति इत्यत्र गल् धातुः लट्लकारः प्रथमपुरुषः एकवचनम् अस्ति, अर्थात् गलनं भवति। अपक्षीयते इत्यत्र अप उपसर्गः क्षि धातुः लट्लकारः प्रथमपुरुषः एकवचनम् अस्ति। नष्टं भवति इत्यर्थः। अन्यानि इत्यत्र अन्य इति अकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः बहुवचनम् अस्ति, अर्थात् अन्यवस्तूनि। विनश्य इत्यत्र वि उपसर्गः नश् धातुः ल्यप्रत्ययः अस्ति। एतत् अव्ययपदं नष्टः भूत्वा इत्यर्थं बोधयति।
मृत्तिकायाम् इत्यत्र मृत्तिका इति आकारान्तस्त्रीलिङ्गशब्दः सप्तमी विभक्तिः एकवचनम् अस्ति। मृदायाम् इत्यर्थः। मिट्टी में इति हिन्द्यर्थः। विलीयन्ते इत्यत्र वि उपसर्गः ली धातुः लट्लकारः प्रथमपुरुषः बहुवचनम् अस्ति। विलीनानि भवन्ति इत्यर्थः। मित्राणि, अधुना अस्य वाक्यस्य भावम् अवगच्छामः। न शक्नुमः अर्थात् न अर्हामः। वाक्ये वयम् इति पदं कासां कृते प्रयुक्तम्? वाक्ये वयम् इति पदं छात्राणां कृते प्रयुक्तम्। छात्राः किं कर्तुं न शक्नुवन्ति? छात्राः द्रष्टुं न शक्नुवन्ति। छात्राः कान् द्रष्टुं न शक्नुवन्ति? छात्राः परिणामान् द्रष्टुं न शक्नुवन्ति। छात्राः कीदृशान् परिणामान् द्रष्टुं न शक्नुवन्ति? छात्राः घातकान् परिणामान् द्रष्टुं न शक्नुवन्ति। छात्राः पुनः कीदृशान् घातकान् परिणामान् द्रष्टुं न शक्नुवन्ति? छात्राः दूरगामिनः घातकान् परिणामान् द्रष्टुं न शक्नुवन्ति। छात्राः कस्य दूरगामिनः घातकान् परिणामान् द्रष्टुं न शक्नुवन्ति? छात्राः प्लास्टिकस्य दूरगामिनः घातकान् परिणामान् द्रष्टुं न शक्नुवन्ति। न गलति अर्थात् गलनं न भवति। किं न गलति? प्लास्टिकं न गलति। प्लास्टिकं कदा न गलति? प्लास्टिकं कदापि न गलति। किं न अपक्षीयते? प्लास्टिकं न अपक्षीयते। विलीयन्ते अर्थात् नष्टानि भवन्ति। कानि विलीयन्ते? अन्यानि वस्तूनि विलीयन्ते। अन्यानि वस्तूनि कथं विलीयन्ते? अन्यानि वस्तूनि विनश्य विलीयन्ते। अन्यानि वस्तूनि विनश्य कस्यां विलीयन्ते? अन्यानि वस्तूनि विनश्य मृत्तिकायां विलीयन्ते। अग्रिमं संवादं पठामः। चेनम्मा वदति, प्लास्टिकस्य मृत्तिकायां लयाभावात् अस्माकं पर्यावरणस्य कृते महती क्षतिः भवति। रिपञ्ची वदति, एकेन पदार्थेन अपरः पदार्थः सृज्यते अथवा विनष्टं वस्तु मृत्तिकायां मिलति, परं प्लास्टिके इयं प्रक्रिया असम्भवा एव। अधुना शब्दार्थान् पश्यन्तु। प्लास्टिकस्य इत्यत्र प्लास्टिक इति अकारान्तनपुंसकलिङ्गशब्दः षष्ठी विभक्तिः एकवचनम् अस्ति, अर्थात् प्लास्टिक्के इति हिन्द्याम्। मृत्तिकायाम् इत्यत्र मृत्तिका इति आकारान्तस्त्रीलिङ्गशब्दः सप्तमी विभक्तिः एकवचनम् अस्ति। मृदायाम् इत्यर्थः। लयाभावात् इत्यत्र लयाभाव इति अकारान्तपुल्लिङ्गशब्दः पञ्चमी विभक्तिः एकवचनम् अस्ति। विलयस्य अभावकारणात् इत्यर्थः। अस्माकम् इत्यत्र अस्मद् इति दकारान्तसर्वनामशब्दः षष्ठी विभक्तिः बहुवचनम् अस्ति, अर्थात् मनुष्याणाम्। पर्यावरणस्य इत्यत्र पर्यावरण इति अकारान्तनपुंसकलिङ्गशब्दः षष्ठी विभक्तिः एकवचनम् अस्ति। प्रकृतेः अथवा वातावरणस्य। महती इत्यत्र महती इति ईकारान्तस्त्रीलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् अत्यधिका।
क्षतिः इत्यत्र क्षति इति इकारान्तस्त्रीलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। इत्युक्ते हानिः। महती क्षतिः इत्यत्र महती इति विशेषणं, क्षतिः इति विशेष्यम् अस्ति। अतः पदद्वयमपि स्त्रीलिङ्गे एकवचने अस्ति। एकेन पदार्थेन, अत्र एकेन इति विशेषणं, पदार्थेन इति विशेष्यम् अस्ति, अर्थात् एकपदार्थद्वारा। अपरः इत्यत्र अपर इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् अन्यः। सृज्यते इत्यत्र सृज् धातुः कर्मणि लट्लकारः प्रथमपुरुषः एकवचनम् अस्ति। निर्मीयते इत्यर्थः। विनष्टम् इत्यत्र विनष्ट इति अकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। नष्टम् इत्यर्थः। वस्तु इत्यत्र वस्तु इति उकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् पदार्थम्। मृत्तिकायाम् इत्यत्र मृत्तिका इति आकारान्तस्त्रीलिङ्गशब्दः सप्तमी विभक्तिः एकवचनम् अस्ति। मृदायाम् इत्यर्थः। मिलति इत्यत्र मिल् धातुः लट्लकारः प्रथमपुरुषः एकवचनम् अस्ति, अर्थात् विलयम् भवति। इयम् इत्यत्र इदम् इति मकारान्तसर्वनामशब्दः स्त्रीलिङ्गम् प्रथमा विभक्तिः एकवचनम् अस्ति। एषा इत्यर्थः। प्रक्रिया इत्यत्र प्रक्रिया इति आकारान्तस्त्रीलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् विधिः। असम्भवा इत्यत्र असम्भवा इति आकारान्तस्त्रीलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, इत्युक्ते अशक्ता। अधुना प्रश्नोत्तराणां माध्यमेन भावार्थं जानीमः। भवति अर्थात् जायते। का भवति? क्षतिः भवति। कीदृशी क्षतिः भवति? महती क्षतिः भवति। कस्य कृते महती क्षतिः भवति? पर्यावरणस्य कृते महती क्षतिः भवति। केषां पर्यावरणस्य कृते महती क्षतिः भवति? अस्माकं पर्यावरणस्य कृते महती क्षतिः भवति। वाक्ये अस्माकम् इति पदं केषां कृते प्रयुक्तम्? वाक्ये अस्माकम् इति पदं मानवानां कृते प्रयुक्तम्। कस्मात् अस्माकं पर्यावरणस्य कृते महती क्षतिः भवति? लयाभावात् अस्माकं पर्यावरणस्य कृते महती क्षतिः भवति। कुत्र लयाभावात् अस्माकं पर्यावरणस्य कृते महती क्षतिः भवति? मृत्तिकायां लयाभावात् अस्माकं पर्यावरणस्य कृते महती क्षतिः भवति। कस्य मृत्तिकायां लयाभावात् अस्माकं पर्यावरणस्य कृते महती क्षतिः भवति? प्लास्टिकस्य मृत्तिकायां लयाभावात् अस्माकं पर्यावरणस्य कृते महती क्षतिः भवति। सृज्यते अर्थात् निर्मीयते। कः सृज्यते? पदार्थः सृज्यते। कीदृशः पदार्थः सृज्यते? अपरः पदार्थः सृज्यते। केन अपरः पदार्थः सृज्यते?
एकेन पदार्थेन अपरः पदार्थः सृज्यते। किं मृत्तिकायां मिलति? विनष्टं वस्तु मृत्तिकायां मिलति। प्लास्टिके इयं प्रक्रिया कथम् अस्ति? प्लास्टिके इयं प्रक्रिया असम्भवा एव अस्ति। अग्रिमं संवादं पठामः। परमिन्दर् वदति, कल्पयतु यदि 100 वर्षाणि यावत् प्लास्टिकनिर्मितानां पदार्थानां निर्माणप्रक्रिया पृथिव्यां प्रचलिष्यति तर्हि किं स्यात्? सर्वाः सखेदं विमृशन्ति। इदानीम् अस्य वाक्यस्य शब्दार्थान् पश्यामः। कल्पयतु इत्यत्र कल्पधातुः लोट्लकारः प्रथमपुरुषः एकवचनं वर्तते। कल्पनां करोतु इत्यर्थः। 100 इत्यत्र 100 इति अकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। 100 इति हिन्द्यर्थः। वर्षाणि इत्यत्र वर्ष इति अकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः बहुवचनम् अस्ति। अब्दाः इत्यर्थः। यावत् इति अव्ययपदं पर्यन्तम् इत्यर्थं बोधयति। प्लास्टिकनिर्मितानाम् अर्थात् प्लास्टिकपदार्थेन रचितानां। पदार्थानाम् इत्यत्र पदार्थ इति अकारान्तपुल्लिङ्गशब्दः षष्ठी विभक्तिः बहुवचनम् अस्ति, अर्थात् वस्तूनां। पृथिव्याम् इत्यत्र पृथिवी इति ईकारान्तस्त्रीलिङ्गशब्दः सप्तमी विभक्तिः एकवचनम् अस्ति। भूमौ इत्यर्थः। प्रचलिष्यति इत्यत्र प्र उपसर्गः चल् धातुः लृट्लकारः प्रथमपुरुषः एकवचनं वर्तते, अर्थात् भविष्यति। सर्वाः इत्यत्र सर्वा इति आकारान्तसर्वनामशब्दः स्त्रीलिङ्गं प्रथमा विभक्तिः बहुवचनम् अस्ति, अर्थात् बालिकाः। सखेदम् इति अव्ययपदम् अस्ति, इत्युक्ते दुःखेन। विमृशन्ति इत्यत्र वि उपसर्गः मृष్ धातुः लट्लकारः प्रथमपुरुषः बहुवचनम् अस्ति। विचारं कुर्वन्ति इत्यर्थः। अधुना भावार्थम् अवगच्छामः। प्रचलिष्यति अर्थात् भविष्यति। कुत्र प्रचलिष्यति? पृथिव्यां प्रचलिष्यति। पृथिव्यां का प्रचलिष्यति? पृथिव्यां निर्माणप्रक्रिया प्रचलिष्यति। केषां निर्माणप्रक्रिया पृथिव्यां प्रचलिष्यति? पदार्थानां निर्माणप्रक्रिया पृथिव्यां प्रचलिष्यति। कीदृशानां पदार्थानां निर्माणप्रक्रिया पृथिव्यां प्रचलिष्यति? प्लास्टिकनिर्मितानां पदार्थानां निर्माणप्रक्रिया पृथिव्यां प्रचलिष्यति। विमृशन्ति अर्थात् विचारं कुर्वन्ति। काः विमृशन्ति? सर्वाः विमृशन्ति। सर्वाः कथं विमृशन्ति? सर्वाः सखेदं विमृशन्ति। अग्रिमं संवादं पठामः। रोजलिन् वदति, अत्र विषादेन किं? सर्वप्रथमं तु शिक्षकाणां सहयोगेन प्लास्टिकस्य विविधपक्षाः विचारणीयाः। अस्माकं प्रयासोऽपि पर्यावरणस्य रक्षणे अपेक्षितः। अधुना अस्य वाक्यस्य शब्दार्थान् पश्यन्तु। अत्र इति अव्ययपदम् अस्ति, अर्थात् अस्मिन् विषये। विषादेन इत्यत्र विषाद इति अकारान्तपुल्लिङ्गशब्दः तृतीया विभक्तिः
एकवचनम् अस्ति। दुःखेन इत्यर्थः। सर्वप्रथमम् इत्यत्र सर्वप्रथम इति अकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। प्रथमतया इत्यर्थः। शिक्षकाणाम् इत्यत्र शिक्षक इति अकारान्तपुल्लिङ्गशब्दः षष्ठी विभक्तिः बहुवचनम् अस्ति। अध्यापकानाम् इत्यर्थः। सहयोगेन इत्यत्र सहयोग इति अकारान्तपुल्लिङ्गशब्दः तृतीया विभक्तिः एकवचनम् अस्ति। अर्थात् साहाय्येन। विविधपक्षाः इत्यत्र विविधपक्ष इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः बहुवचनम् अस्ति। अर्थात् विभिन्नविषयाः। विचारणीयाः इत्यत्र विचारणीय इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः बहुवचनम् अस्ति। चिन्तनीयाः इत्यर्थः। अस्माकम् इत्यत्र अस्मद् इति दकारान्तसर्वनामशब्दः षष्ठी विभक्तिः बहुवचनम् अस्ति। अर्थात् छात्राणाम्। प्रयासः इत्यत्र प्रयास इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। प्रयत्नः इत्यर्थः। रक्षणे इत्यत्र रक्षण इति अकारान्तनपुंसकलिङ्गशब्दः सप्तमी विभक्तिः एकवचनम् अस्ति। अर्थात् संरक्षणार्थम्। अपेक्षितः इत्यत्र अपेक्षित इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। वाञ्छितः अथवा आवश्यकः इत्यर्थः। मित्राणि, इदानीं प्रश्नोत्तराणां माध्यमेन भावार्थं जानीमः। विचारणीयाः अर्थात् चिन्तनीयाः। के विचारणीयाः? विविधपक्षाः विचारणीयाः। कस्य विविधपक्षाः विचारणीयाः? प्लास्टिकस्य विविधपक्षाः विचारणीयाः। केन प्लास्टिकस्य विविधपक्षाः विचारणीयाः? सहयोगेन प्लास्टिकस्य विविधपक्षाः विचारणीयाः। केषां सहयोगेन प्लास्टिकस्य विविधपक्षाः विचारणीयाः? शिक्षकाणां सहयोगेन प्लास्टिकस्य विविधपक्षाः विचारणीयाः। कदा शिक्षकाणां सहयोगेन प्लास्टिकस्य विविधपक्षाः विचारणीयाः? सर्वप्रथमं शिक्षकाणां सहयोगेन प्लास्टिकस्य विविधपक्षाः विचारणीयाः। अपेक्षितः अर्थात् वाञ्छितः अथवा आवश्यकः। कः अपेक्षितः? प्रयासः अपेक्षितः। कुत्र प्रयासः अपेक्षितः? रक्षणे प्रयासः अपेक्षितः। कस्य रक्षणे प्रयासः अपेक्षितः? पर्यावरणस्य रक्षणे प्रयासः अपेक्षितः। पर्यावरणस्य रक्षणे केषां प्रयासः अपेक्षितः? पर्यावरणस्य रक्षणे अस्माकं प्रयासः अपेक्षितः। मित्राणि, एतावता अस्माभिः रुचिरा इति संस्कृतपाठ्यपुस्तकस्य 12 पाठः पठितः। अग्रिमे पाठे पुनः मिलामः। धन्यवादः।